ओ अस्तु रिकार्डिंग ऑन अस्ति। अस्तु महोदय समयः जातः आरम्भं करोतु यथेच्छम्। प्रार्थना श्लोकं करोमि प्रथमम् अनन्तरम् आरभामहे। क्षम्यतां श्रूयते महोदय। सर्वेभ्यो अपि सम्यक् श्रूयते किल? आम्। ॐ वागीशाद्यास्मनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्यास्यस्तन्नमामि गजाननं शारदा शारदां भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। रामनारायणः इति मम नामधेयम्। सर्वे अपि प्रायः मां जानन्ति एव। अन्यान् सहपाठिनान् एव अद्य अहं पाठयामि, अतः पाठनम् इति मास्तु, प्रायः परस्परं मिलित्वा पठामः इति एव कृपया मन्यन्तु। किमर्थम् इत्युक्ते मम अस्मिन् विषये मम पाण्डित्यं वा क्रमशः अध्ययनं वा न अभवत्। केवलं किञ्चित् इतः पूर्वं पठित्वा अहं पाठयितुं प्रयत्नं कुर्वन् अस्मि। अतः अनन्तरं अस्माकं कोविदा पाठ्यक्रमस्य अष्टमनवम पाठयोः एषः अयं विषयः वर्तते, छन्दः इति विषयः। अतः किञ्चित् अपि सौम्या भगिन्याः मुद्रणं श्रुत्वा अनन्तरं किञ्चित् तत्र किञ्चित् जालपुटे किञ्चित् अन्वेषणं कृत्वा अनन्तरं 10th स्टैण्डर्ड् बुक् अस्ति अस्माकं प्रति, तत्रापि किञ्चित् दृष्ट्वा अहं एतद् प्रस्तुतवान्। आरभामहे। मम अभिप्रायः अस्ति, किञ्चित् अत्र कण्ठस्थीय श्लोकाः केचन वर्तन्ते, अतः प्रति सप्ताहे प्रतिवर्गे वयं प्रतिवर्गं वयम् एतत् प्रथमं कण्ठस्थीकरणश्लोकानाम् अध्ययनं कुर्मः। अतः यथा वयं तस्य अप्लिकेशन् कुर्मः तस्मिन् समये महत् लाभाय भवति। प्रथमं अस्माकं सम्प्रदायम् अनुसृत्य सर्वेषामपि शास्त्राणां गुरुपरम्परा एका वर्तते किल, तादृशं छन्दसः अपि गुरुपरम्परा एका वर्तते। अहं पठामि, कृपया अनुपठन्तु। सर्वेपि मिलित्वा अपि अनुपठन्तु, अनुवदन्तु। क्षम्यतां महोदय, फुल् स्क्रीन् कर्तुं शक्नोति वा? आम्। धन्यवादः। छन्दो ज्ञानमिदं भवात् भगवतो लेभे सुराणां गुरुः तस्मात् दुश्चवनः ततो सुरगुरुः माण्डव्यनाम्ना ततः
माण्डव्यादपि सैतवस्ततः ऋषिर्यास्कस्ततः पिङ्गळः तस्येदं यशसा गुरोर्भुवि धृतं प्राप्यास्मदाद्यः क्रमात् अतः अत्र निर्दिष्टमस्ति छन्दो ज्ञानम् इति छन्दः इति विषयः भवात् शिवात् परमेश्वरात् प्रथमं बृहस्पतेः गतम् अनन्तरं बृहस्पतेः दुश्चवनं प्रति गतम् अनन्तरं दुश्चवनात् असुरगुरुं प्रति गतम् अतः शुक्राचार्यं प्रति गतम् अनन्तरं तस्मात् माण्डव्यः पुनः तस्मात् सैतवः ततः अनन्तरं तस्मात् पुनः यास्कः अनन्तरं पिङ्गळः अतः अस्माकं आधुनिककाले प्रथमः गुरुः क्रमशः शिवस्य आरम्भं भूत्वा पिङ्गळाचार्यपर्यन्तम् आगतम् एतत् शास्त्रम् अनन्तरं अस्माभिः लब्धम् एतत् अनन्तरं पुनः कश्चन श्लोकाः अहं कोविदपुस्तकात् किञ्चित् तस्य अन्वेषणं कृत्वा पुनः मिलित्वा एकस्मिन् स्लैड् मध्ये स्थापितवान् अस्मि एतेषां श्लोकानामपि वयम् अध्ययनं कुर्मश्चेत् प्रायः लाभाय भवति परीक्षायामपि आदिमध्यावसानेषु यरता यान्ति लाघवम् केनापि उच्यते वा आदिमध्यावसानेषु यरता यान्ति लाघवम् भजसा गौरवं यान्ति मनौ तु गुरुलाघवम् एषः प्रथमः श्लोकः अनन्तरं यमाता राजभानसलगम् स्यादिन्द्रवज्रा यदि तौ जगौगः उपेन्द्रवज्रा जतजास्ततो गौ वसन्ततिलका तभजा जगौगः पंचमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः गुरुषष्ठं च पादानां चतुर्णां स्यादनुष्टुभिः श्लोके षष्ठं गुरुज्ञेयम् सर्वत्र लघुपञ्चमम् द्वितीयचतुर्थयोर्हस्वम् सप्तमं गुरुचान्ययोः तत्र तद् कर्तुं न अर्हामः महोदय तद् उपरि न गच्छति महोदय द्वितीय अन्तिम पाद
द्वितीयचतुर्थयोः द्वितीयतुर्ययोः द्वितीयतुर्ययोः क्षम्यतां द्वितीयतुर्ययोः ह्रस्वं द्वितीयतुर्ययोर्ह्रस्वं सप्तमं गुरुचान्ययोः सप्तमं पुरुचाद्ययोः। अतः एतेषु श्लोकेषु केषाञ्चन श्लोकानां डायरेक्ट् अप्लिकेशन् भवति अस्माकम् अवगमने। अतः पुनः पुनः वयं प्रतिवारे वयं कण्ठस्थं कुर्मश्चेत् लाभाय भवति। अनन्तरं छन्दस् इति सकारान्त स्त्रीलिङ्गप्रातिपदिकम् इति मन्ये। छन्दः छन्दसि छन्दांसि इति तस्य रूपः भवति। छन्दयति इति अर्थः आह्लादयति। अतः किं वदामः आनन्दं करोति अथवा प्रसीदते इति अर्थः भवति। आह्लादयति इति अर्थः। अक्षराणां विन्यासः तत्र किम् इत्युक्ते एकस्मिन् श्लोके के कति अक्षराणि भवन्ति तेषां क्रमशः विन्यासः इत्युक्ते क्रमशः कौण्टिङ्ग् गणना इति विन्यासः इति वयं वदामः। अनन्तरं वयं पश्यामश्चेत् एकस्मिन् पुटे वयं पश्यामः वृत्तम् इति पदं भवति, अन्यस्मिन् सन्दर्भे छन्दः इति पदं भवति। अस्माकं स्तरे मया यत् अवगम्यते वयं केवलं तद् समानरूपम् इति प्रथमं स्वीकुर्मः, परन्तु समानं न। छन्दः इति कश्चन भेदः अस्ति, वृत्तम् इति कश्चन तस्मिन् अर्थे अपि कश्चन भेदः अस्ति, परन्तु अस्माकम् अधुना वयं समानरूपत्वम् इति वयं भावयामः। छन्दस्सूत्राणि सर्वाणि अपि पिङ्गळाचार्यैः एव कृतानि। अनन्तरं अस्माकं रेफरेन्स् बुक् अस्ति वृत्नरत्नाकरः इति, तद् अपि केदारभट्टेन निर्मितं पुस्तकं ग्रन्थं। वयं सर्वं जानीमः यत् वेदस्य षडङ्गाः भवन्ति। षडङ्गेषु छन्दः एकः। वेदपुरुषस्य पादौ छन्दः इति मन्यते। छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ पठ्यते। ज्योतिषामयनं चक्षुर्निरुक्तं श्रोत्रमुच्यते। शिक्षाघ्राणं तु वेदस्य मुखं व्याकरणं स्मृतं। तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते इति कथ्यते। इत्युक्ते वेदस्य अध्ययनं यथा एकः करोति चेत् षडङ्गेण करणीयम् इति। अत्र छन्दः वेदपुरुषस्य पादौ इति ऋषयः वदन्ति। तस्य तात्पर्यः कश्चन वर्तते एव। अहं तद् अवगन्तुं प्रयत्नं कृतवान्, परन्तु सम्यक् मया न अवगम्यते। किमर्थं छन्दः पादौ, कल्पः इति हस्तौ, अनन्तरं शिक्षा इति घ्राणेन्द्रियम् इति। किञ्चित् वयम् ऊहा कर्तुमेव शक्नुमः। किमर्थं ज्योतिषम् इति नयन चक्षुर् इव इति तत्र तोलनं क्रियते इति अस्माभिः ऊहा कर्तुम् अर्हामः किञ्चित्, परन्तु तद् स्पष्टरीत्या कुत्रापि मया न दृष्टं। यतः भवन्तः दृश्यन्ते चेत्, भवद्भिः दृश्यते चेत् कृपया प्रेषयन्तु। सर्वेषां, यथा मया दृष्टं, सर्वेषां भाषाणाम् अपि अथवा सर्वासु भाषासु अपि प्रायः छन्दः रूपेण किमपि भवति। इंग्लिश वा, तमिळ् वा,
कन्नडा वा किमपि भवति, परन्तु छन्दसः वैशिष्ट्यं भवति तत्र एतत्तु बृहत् कार्यमस्ति। मोर् देन् 600 मीटर्स् इति बहु स्पष्टतया ऋषिभिः निर्मितम्। इतोपि छन्दस् अनुसृत्य रसभाव विवरणमपि तत्र भवति। शृङ्गाररसं वा भक्तिरसं वा तद् वयं जानीमः किल, नवरसाः भवन्ति अस्माकं कोविद पाठ्यक्रमे अपि निर्दिष्टाः तत्र। It is thought that there is a connection between certain chandas and a particular emotion, and definitely leading all the way up to spiritual experience. तद् वयम् अनुभवामः यथा वयं श्लोकस्य पठनं कुर्मः, अस्माभिः वयम् अवगन्तुं शक्नुमः। संस्कृते छन्दः यद् अस्ति, it is highly mathematical and systematic, just like the entire language of Sanskritam itself is made. Chandas in particular is highly mathematical and systematic, and tatra श्लोकस्य कण्ठस्थीकरणार्थमपि तत् छन्दसि एव, एकस्मिन् छन्दसि एव यत् छन्दसः विषयः, छन्दसः विषयं यत् सूचयति, एकस्मिन् श्लोके एव तद् वर्तते। उदाहरणार्थम् इतः पूर्वं मया प्रकटितम् अत्र। यथा वयं पश्यामश्चेत् तत्र स्यादिन्द्रवज्रा यदि तौ जगौ गः इत्यस्मिन् श्लोके एव कोड् अस्ति। इन्द्रवज्रा इति छन्दसि अक्षराणि कथं तत्र निर्दिष्टानि भवन्ति इति श्लोके एव अन्तर्गतम्। It is like a secret code hidden within the shloka itself, describing the chandas. So if there is a particular, if we want to know the lakshana for a chandas, that lakshana is hidden in the shlokam itself. Anantaram, क्षम्यतां महोदय, सर्वाणां छन्दसाम् एवं भवति वा? प्रायः महोदय वृत्तरत्नाकरे सर्वासां छन्दसामपि विवरणं तादृशमेव दृश्यते। अस्तु। अनन्तरं परिचयार्थं केचन छन्दसः प्रतिभाषा वयं किञ्चित् पठामः। वर्णः इति अस्ति। साधारणतया वर्णः इत्युक्ते अस्माभिः एका विशिष्टा ध्वनिः श्रूयते चेत् वर्णः इति वयं कथयामः। इत्युक्ते अ, आ, इ तादृशं स्वरः, नो चेत् क, ख, ग, घ इति व्यञ्जनवर्णाः। परन्तु छन्दसि अक्षरम् इति एव वयं अवगमनं दद्मः। तत्र एव वयं किञ्चित् अवगमनं दद्मः अक्षरम् इति। किञ्चित् तयोर्मध्ये भेदः भवति एव। अहं यावत् शक्यम् अहं तद् तद् वक्तुं प्रयत्नं करोमि। अक्षरम् इति एकस्मिन् श्वासे वयं यस्य उच्चारणं कुर्मः तद् वयम् अक्षरम् इति वदामः।
स्वराक्षराणि भवन्ति एव किल, सर्वे अपि जानन्ति, परन्तु they are the same as what we say. They could still be considered varnas, but if you say ik will be merely a varna, परन्तु ka इति वयं वदामः तद् तु अक्षरं भवति. क अ इत्यनयोः वर्णयोः एकीकरणं भूत्वा यथा वयं का अथवा सु अथवाक्षा इति वयं वदामः, तत्रक्षा पश्यन्तु, इक् प्लस इष् प्लस अ इति भवति, परन्तु सर्वान् अपि मिलित्वा वयंक्षा इति एव वदामः, तत् एकमेव अक्षरं भवति. तादृशं रुम् हुम् इति एकमेव अक्षरं भवति. यद्यपि वयं पश्यामः रुम् इति अक्षरद्वयम् इति भासते, रुम् इति एकमेव अक्षरं भवति. तत्र वर्णद्वयं भवति एव, परन्तु अक्षरं तु एकमेव अक्षरं. रु इम् इति वर्णद्वयं तत्र भवति, परन्तु अक्षरगणने एकमेव अक्षरं भवति. अत्र किमपि कोऽपि प्रश्नः वर्तते चेत् कृपया पृच्छन्तु. एतत् प्रथमः स्तरः अतीत मुख्यः अत्र अवगमने. यथा वयम् अग्रे सरामः, एतस्य ज्ञानं विना वयम् अग्रे न गन्तुं न शक्नुमः. अक्षरम् इति एकस्मिन् श्वासे यस्य उच्चारणं भवति, अतः सर्वे अपि स्वराक्षराणि, अनन्तरं व्यञ्जन अक्षराणि वयं वदामः किल, गुणिताक्षराणि इति वयं वदामः. अतः व्यञ्जनस्य स्वरेण सह मिलित्वा यद् अस्माभिः श्रूयते तद् एकमेव अक्षरं भवति. तत्र कश्चन कोऽपि प्रश्नः अस्ति वा? स्वराणां विषये तत्र each swara is an aksharam eva. Yeah, so each swara you can consider it to be a varna also, but yes, it is also an aksharam. साधारणतया व्यञ्जनस्य पृथक् उच्चारणं न भवति. वयं क ख इति वयं न वदामः, का खा गा घा इत्येव वयं वदामः, स्वरं मिलित्वा एव वदामः. अतः अक्षरम् तत्र अस्माभिः यत् अवगम्यते तत्र स्वराक्षराणि सर्वाणि अपि, अनन्तरं व्यञ्जनाक्षराणि. Akshara is always combined with the what swara. Usually, when a Vyanjana is not pronounced separately, it is mixed with the swara when we pronounce it, right? Even when you take rum, for example, ir, u, im, iti bhavati kila. Tatrapi, so it is together. It is one akshara. Swara is avashyakam. Correct. To bring out a sound, usually it comes with the swara intuitively. Yes. Yeah. Tatra matra iti अन्य विषयः. विसर्गस्य अनुस्वारस्य अक्षरम् इति चिन्तयितुं शक्नुमः वा? आं महोदय, तद् अक्षरमेव. कः अह इति तद् अक्षरम्, एकमेव अक्षरम्. धन्यवादः. अनन्तरं that has to be said with the swara. Swaram vina, swaram vina, swarena vina, visargah Ayogavaga. शक्नुमः. करेक्ट्. अनन्तरं मात्रा इति अन्यः विषयः. तत्र उच्चारणकालस्य मापनं वा मेषर्मेण्ट् वदतु. अतः यथा वयं ह्रस्वाक्षराणाम् उच्चारणं कुर्मः, क भ त क्ष मु लि तृ इति
ह्रस्वाक्षराणाम् उच्चारणं यथा वयं कुर्मः मात्रा एका एव परन्तु मात्रद्वयं यदा भवति यथा वयं दीर्घाक्षराणाम् उच्चारणं कुर्मः कै भा ला मी क्षौ इति वयं जानीमः किल ए ऐ ओ औ संस्कृते दीर्घाक्षराणि एव तेषां ह्रस्वः नास्ति तमिळ् भाषायां यथा वयं पश्यामश्चेत् ये ए इति ह्रस्व दीर्घ द्वयम् अपि भवति परन्तु संस्कृते कै एकमेव दीर्घमेव अनन्तरं द्मी इति अपि क्षौ ए ऐ ओ औ इत्येतानि अक्षराणि दीर्घाक्षराणि एव अनन्तरं आ ई उ ऋ एतानि अपि दीर्घाक्षराणि एव अतः तत् तेषां मात्राकालं द्वे उपद्मानीयस्य मध्ये भवति किल एकं न उपद्मानीयस्य मात्राकालं तद् अहं न जानामि उपद्मानीयस्य अनन्तरं जिह्वामूल्यस्य तत्र अर्धमात्रा एकार्थम् अर्धमात्रा आम् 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 अनन्तरं जिह्वामूल्य उपत्मानीय द्विमात्रा न अर्धमात्रा द्विमात्रा इति दीर्घाक्षराणामेव द्विमात्रा अहं चिन्तयामि कृपया म्यूट् करोतु महोदय माता अनन्तरं तत्र छन्दः द्विविधं भवति अक्षरच्छन्दः इति तस्मिन् विषये एव वयम् अधिकतया वयं पठामः एतस्मिन् पाठ्यक्रमे अपि अक्षरच्छन्दः इति अनन्तरं मात्राच्छन्दः इति छन्दसः ज्ञानं मम नास्ति तत्र कोविदा पुस्तके अपि नास्ति प्रायः वयं किञ्चित् तस्य परिचयार्थं किञ्चित् वयं द्रष्टुं शक्नुमः समयः अस्ति चेत् छन्दसः एव तत्र अधिकं विवरणं दत्तमस्ति आङ्ग्लभाषायां सिलबिक् मीटर् इति वयं वदामः सिलबल् इति वयं वदामः किल आङ्ग्लभाषायां तस्मिन् विषये तस्य एव एतस्य छन्दसः एव वृत्तम् इति वयं वदामः अतः मया यथा पूर्वोक्तं छन्दस् इस् not always equal to vrittam. It is used interchangeably and loosely as vrittam. So many times people will say this is in this particular vrittam and this is in this particular chandas, and they may interchangeably use it. They may say vasanta tilakam vasanta tilaka vrittam or vasanta tilaka chandas iti. So like that they can say, they can use that interchangeably, but essentially vrittam is a type of chandas. More specifically, it is more or less it is an akshara chandas. It refers to a type of chandas called akshara chandas. Akshara chandasi api samavrittani, ardha samavrittani, vishamavrittani iti भेदाः वर्तन्ते अग्रे वयं पश्यामः. अद्य वर्गे वयं केवलं एतस्य अध्ययनं कुर्मः अक्षराणां गणना कथं भवति इति. यथा वयम् अग्रे यथा वयं गच्छामः ज्ञानार्थमपि छन्दसः ज्ञानार्थमपि लाभाय भवति, परन्तु परीक्षायामपि ते प्रश्नरूपेण आगच्छन्ति. एकं पदं दत्वा अथवा एकं श्लोकं दत्वा तत्र वदन्ति अक्षराणां गणना क्रियताम् अथवा लघु
गुरु चिह्नं स्थापयन्तु इति तद् वयम् अग्रे पश्यामः। कथं गण्यते इत्युक्ते प्रथमाक्षरात् आरभ्य वयं गणनं कुर्मः। तत्र एकस्मात् स्वरात् आरभ्य अन्यस्वरपर्यन्तं स्वराक्षरपर्यन्तम् एकम् अक्षरं भवति। पुनः वदामि, एकस्मात् स्वराक्षरात् आरभ्य स्वराक्षरपर्यन्तम् एकम् अक्षरम् इति वयं गणयामः। तत्र वयं किं कुर्मः इत्युक्ते we will drop the first swara but we will include the next swara. So let me exemplify this. तत्र भर्गो देवस्य धीमहि इति पादः। तत्र भा इति इब् प्लस् अ, भ प्लस् अ। इर्गो इत्यत्र इर् प्लस् ig. It is not ga, it is ig plus o. I have mentioned ga but it is actually ig. Let me correct it. तत्र annotate इति नास्ति। किमर्थं? प्रायः annotate इति न दृश्यते महोदय, चिन्ता मास्तु। ig भवान् स्थापयितुं शक्नोति चेत् कृपया स्थापयतु। इर् प्लस् इग् प्लस् ओ तत्र। अनन्तरं दे इति अस्ति, इद् प्लस् ए। बा इत्यत्र इब् प्लस् अ। स्य इत्यत्र इस् प्लस् इ प्लस् अ। धी इत्यत्र इद् प्लस् इ। अनन्तरं म तत्र इम् प्लस् आ। हि इति इह् प्लस् इ। तत्र पश्यन्तु, we will first start with bha, so that is the pratamaksharam, so that we will count bha. Then for irgo we will start with this akara here. From bhargo we will take the, from bha we will take the a and we'll go all the way up to o, but then we will drop that first swara. So we will count ir plus ig plus o as one akshara. Same thing if you look at this day, id plus a. So we are not including this o here from the previous akshara. So we have dropped that swara and we go all the way up to the next swara that we see. So vishayah asti prati अक्षरस्यापि वयं सम्यक् तस्य छेदं कृत्वा प्रथमं यथा वयं लिखामश्चेत् तद् साधु भवति। नो चेत् वयं अशुद्धरूपेण वयं गणना कुर्मः। इद् प्लस् अत्र अनन्तरं इफ् यु टेक् बा, we have dropped this ekara from they, so we are not including that. We start with if and we go all the way to we go to a. So tatrapi pashyatu isya, is plus e plus a. So if you look at this, we are going all the way to the next swara and we are including that next swara also. So this is the most important concept here. Tatra ashta aksharani bhavanti. कथं न गण्यते इति अपि अहं निर्देष्टुम् इच्छामि। साधारणतया यथा वयम् उच्चारणं कुर्मः, भर्गो देवस्य धीमहि इति वयं साधारणतया वयं कुर्मः किल, यथा वयम् उच्चारणं कुर्मः तादृशं कुर्मः। अतः इंट्यूटिवली भर्गो देवस्य धीमहि इति एव यथा वयम् आङ्ग्लभाषां वयं पश्यामश्चेत् तादृशमेव गणना कुर्मः। परन्तु अत्र तादृशं गणयामश्चेत् प्रायः दोषाय भवति। एतस्मिन् स्तरे प्रायः न अष्टाक्षराणि एव, परन्तु यदा कदा दोषाय भवितुम् अर्हति। अतः we have to start with one swara,
go all the way up to the next swara and then drop that previous swara. This is, but if we keep doing it many times, it becomes very easy, and we get very quick at it. तत्र मात्राणां गणना अपि विषय अन्य विषयः. तत्र मात्राणां गणना अपि Naren, can you go to the previous slide, please? So I actually didn't understand the why you have split it like bar, go, they, vas, ya, dhi versus bar, ba, go, they. So why have you split it like that in the earlier one and the next one? तत्र गणना तादृशम् एव भवेत् इति नियमः. स्वरात् आरभ्य अन्यस्वरपर्यन्तं गणना करणीयम् इति. यथा वयम् अग्रे सरामः तथा वयम् उदाहरणानि पश्यामश्चेत् प्रायः किञ्चित् अवगमनं सम्यक् भवति. परन्तु एकस्मात् स्वरात् आरभ्य अन्यस्वरपर्यन्तम् एव गणना भवति. भा इति पृथक्, इर्गो इति पृथक् अक्षरं, दे इति पृथक् अक्षरं, स्य इति पृथक् अक्षरं, तादृशं धीमहि इति. वस् इति य, तत्र वस् य इति वयं छेदं न कुर्मः, तादृशं वयं गणना न कुर्मः. कथम् इत्युक्ते अहं मयापि श्लोकं पठित्वा यः मया ज्ञानं प्राप्तं, प्रायः तद् किमर्थं तादृशं ते दत्तवन्तः इति. There is a reason for it. I'm not able to say it now, but when we look at the shloka, we'll be able to understand it. So is it because like it should end with the swara? Each matra should end with the swara. It ends because with... many times, this is my understanding, right? So many times we will have a samyukta aksharani, right? So if you take a samyukta aksharani, there will sometimes be 3 or 4 consonants. Itsma, Kritsna. Kritsna, for example, right? In those cases, if we don't go all the way up to a swara and rather finish it, if we don't go all the way up to the next swara, we may err in counting the number of aksharas. I guess as we go further, we'll be able to understand it much more clearly. See, if you kind of remember that it is swara to swara, then you will know that swara, each akshara has to end in a swara, and then only, if you think about it in a physiological manner, that is the last sound you hear. The swarasya. So, correct. Even now, just the previous slide, we talked about an aksharam, right? So even when you are pronouncing a vyanjanaksharam, शुद्धरूपेण वयं न कुर्मः किल, स्वराक्षरं मिलित्वा एव वयं कुर्मः. अतः प्रायः तदर्थमेव तादृशः नियमः तत्र निर्मितमस्ति इति भासते. तत्र यदि अन्तिमं वर्णं व्यञ्जनमस्ति चेत् एवं न कर्तुं शक्नुमः. भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्, तत्र अन्तिमं तकारः अस्ति. Yat will be counted as 1. Correct. And you're right. takara is not a varna. T is not a varna. No. So yat will be counted as 1 akshara. Yat. So avasane it will count with the previous swara. Oh, 1 second. Prachodayat. Bhar. Dhiyo yo naha prachodayat. Yat is 1 akshara.
No, but that has a matra, So dvimatra. if it ends in a vyanjana, we will count all the way up to that. Yeah, so avasane, if it is there, if there is a vyanjana, it goes with the previous swara. Correct. यदि अन्तिमवर्णः अस्ति चेत् तदा एव पादान्ते यदा व्यञ्जनं भवति चेत् तादृशं भवति एव पदान्ते. So next is matranam ganana. Tatra it's fairly simple. Bhargo devasya dhimahi ityatra bha iti ekameva matra hrasvaha it hrasvaksharaha hrasvaksharam. Go irgo iti दीर्घाक्षरं गो इत्यस्ति किल. अतः तद् स्वरं दृष्ट्वा एव वयं स्थापयितुं शक्नुमः. स्वराक्षरं दृष्ट्वा एव वयं मात्राकालं तत्र गणना कर्तुम् अर्हामः. इर्गो इति दीर्घाक्षरम्, अतः मात्राद्वयं, दे मात्राद्वयं, व इति एका मात्रा, स्य एका मात्रा, धी इति द्वे मात्रे, मा इति एका मात्रा, हि इति ह्रस्वाक्षरम् एका मात्रा एव. सो मिलित्वा प्रायः 14 मात्राः वा 11 मात्राः. प्रचोदयात् इत्यत्र प्र एकमेव, चो इति मात्राद्वयं, द इति एकमेव, यात् इति मात्राद्वयं, यात् इति एकाक्षररूपेण स्वीकर्तव्यम्. करेक्ट्. परन्तु मात्राद्वयं भवति किल. किमर्थं यात् इति स्वराक्षरम् एव दृष्ट्वा तत्र मात्राणां दीर्घाकारः भवति तत्र. Correct. So if you are counting matras, you have to count only you have to go by the swaraksharas. If it's a hrasva swara, then you get 1 matra kala. If it is dirgha swara, you get 2 matra kalas. So yat ityatra ya iti asti iti karanan matra dvayam eva bhavati. तत्र प्रश्नः वा प्रश्नः अस्ति वा? So this krama एतत्तु कोविदा पुस्तके नास्ति. कथम् अक्षराणां गणना करणीयम् इति प्रायः सम्यक् न दत्तमस्ति. सौम्या महोदयायाः ध्वनिमुद्रणे एव बहु सम्यक् विस्तृते अस्ति एतत्. ततः एव मया अपि स्वीकृतम् एतत्. परन्तु उदाहरणं तु एतत् उदाहरणं नास्ति, अन्य उदाहरणं सा दत्तवती. वयं पश्यामः अत्र कश्चन प्रसिद्धः श्लोकः शिवभुजङ्गात् प्रथमश्लोकः, बहु सुन्दरः श्लोकः. गलद्दानगण्डं मिलद्भृङ्गषण्डं चलच्चारुषुण्डं जगत्त्राणशौण्डं कनद्दन्तकाण्डं विपद्भङ्गचण्डं शिवप्रेमपिण्डं भजे वक्रतुण्डम् इति शिवभुजङ्गस्य शङ्कराचार्यैः कृतः शिवभुजङ्गस्य प्रथमः श्लोकः. गलद्दानगण्डम् इति अस्ति किल. तत्र वयं प्रयत्नं कुर्मः. अहं actually Bhanu Mahodaya, is it possible to make me the host so I can use the annotate tool? प्रयत्नं करोमि एकक्षणम्. Sorry, then we get okay, I think now post annotate apps. अद्य हाउस्फुल् अस्ति. कथम् एतत्
How come I'm not seeing the annotate tool? Sorry, one second more. Okay, I'm not seeing the annotate tool. Okay, I think I can use the one here in the. Okay, I can use the one in the PowerPoint. Okay, so ga. So this we can split this as ig plus a. सर्वैः अपि दृश्यते किल? आं दृश्यते। महोदय दृश्यते। अनन्तरम् इग्. So this is one akshara. This will be il plus a. So up to the next swara was our definition. So this is counted as one akshara, la. So if you take idda, it will be id plus a. So up to that will be one akshara. And then in plus a, na. Ig plus a, ga. In plus id plus anuswara. So in plus id plus plus a plus So if we take this, this will be one aksharam. Ndam. Then same thing. Im plus e, il plus a, id plus ib plus r. Id plus ib plus rikaraha. अथवा ह्रस्व ऋकारः द्बृ इति एकमेव अक्षरं ब्र देन् इंग तत्रापि इंग प्लस इग प्लस आ देन् दिस इज इश् प्लस आ दिस इज सेम थिंग एज द प्रीवियस वन सो इंडम. So if you count the number of akshara here 1 2 3 4 5 6 7 8 9 10 11 12 प्रायः यथा इतः पूर्वं मधुमती महोदयया पृष्टं तत्र वयं फॉर एग्जांपल तत्र भृङ् इति वयं तद् एकमेव अक्षरम् इति वयं स्वीकर्तुं न शक्नुमः. इंट्यूटिवली तादृशं भवितुम् अर्हति. लद् इति एकम् अक्षरं, भृङ् इति एकम् अक्षरं, गा षा षण् इति एकम् अक्षरं, डम् इति एकम् अक्षरम् इति भिन्नरूपेण वयं कर्तुं न अर्हामः इति मन्ये. We can probably try and do it and see if it comes to be the same. तत्र केनापि अन्यः क्रियते वा? चलच्चारुषुण्डम् इत्यस्य sorry. केनापि अन्यः प्रयत्नः क्रियते वा? आं महोदय. चलच्चारुषुण्डम् इत्यस्य अक्षर गणना कृपया क्रियते. Can you go to slideshow? Slideshow, full screen slideshow. So if I go to full screen, I cannot operate. So I was planning to do this. If she said cha is one akshara, I would do this. Okay. So it is easy to count. Oh yeah. Okay, one second. Let me make this bigger. So I can take off all these. एकम् अन्यं कार्यमपि कर्तुं शक्नुमः महोदय. अधुना सम्यक् अस्ति किल? आम् अस्ति.
गूगल टाइपिंग मध्ये अपि कर्तुं शक्नुमः। अस्तु अग्रिमसप्ताहे पश्यामः। सम्यक् न दृश्यते वा? दृश्यते महोदय। इदानीं सम्यक् अस्ति। Ruku Mahadeva has gone through a cataract surgery, so I was asking more for her. No. I can see that. I can see. I made my screen bigger. That's why I'm looking like this. Yeah, that's good. चलच्चारुशुण्डम् इति कृपया अहं करोमि वा महोदय? अस्तु महोदय, कृपया क्रियताम्। कृपया इच् प्लस् आ एकम् अक्षर। Correct. So 1 second, let me take the tool. I'm in a light class. So ich plus a. So let us take this as 1. And then la is il plus a. Yes. So then, so this is very correct, right? So let us, after you do it this way, पुनः एकवारं वयं तद् असमीचीनया अपि वयं कृत्वा वयं पश्यामः सम्यक् भवति वा इति। ला इति il plus a, that is il plus a. Il plus a, correct. Cha is ich plus a dirghakaraha. That is 1 aksharam, correct. 1 aksharam. And then ir plus u, 1 aksharam. And then sh plus u. And then in plus d plus and then j plus a, hrasvakaraha. G plus a, okay, and it plus r plus a, dirgha akaraha. Correct. Then in plus a. So this is it plus it plus ir plus a. Plus a, yeah. Then in plus a, hrasva akaraha. Then ish plus au. Then in plus d plus Now can you please count the number of aksharas total? 12 kila, 12 अक्षराणि किल? Yeah, astu, yeah. तत्र एषः 12 अक्षराणि एव तत्र भवेत् इति नियमः। किमर्थम् इत्युक्ते तद् भुजङ्गप्रयाद वृत्तं भुजङ्गप्रयाद वृत्तम् इति कथयामः। तत्र समवृत्तपादाः तत्र, अतः प्रतिपादे 12 अक्षराणि एव भवेत् इति नियमः। 12 अक्षराणि एव भवेयुः इति नियमः। तत्र पुनः But 12 अक्षराणि the niyama, or all the padas should have whatever number should be the same. Correct. No, for this particular chandas, typically it will be 12, 12, 12 and 12. अतः पुनः वयं किं कुर्मः, एकवारं I've also not tried this. I'm going to try this for the first time. Let us see. Comes to 15. This comes to 15. If you add up the matras, it comes to 15. No, we are on. Okay, so again, so matra chandas is different. That we are not going to learn. We are going to learn only akshara chandas. So matra ganana is just for knowledge. It is not to decide the name of the chandas at all. So in the exams, we will not be asked. It is a very different concept altogether. Matra chandas. So we are not going to concentrate or focus on matra chandas. Akshara chandas eva atra pradhana vishayah. Tasmin vishaya eva patamaha.
केवलम् अवगमनार्थं मया उक्तं मात्रा छन्दस् इति तत्र let us try and do it this way cha lach iti let us try to do lach. It is actually not even letting me split. The mouse is not. I don't even know how to split. I don't know. Okay. Keep it as lacha. You keep it as lacha. That's also not correct. Mahodaya. No, Okay. it's okay. We can count. We can count. You know, even if we don't separate. Bhanu Mahodaya, Mahodaya, I have one doubt in the second line. Jagatrana. Can't we take ja as one letter and gat and tra? Can't we separate it that way, Mahodaya? So if you take gat, right? So if you take gat, but then you have to end with a swarakshara, right? When you are counting the aksharam, you have to end with a swarakshara. So if you take gat, it will be a vyanjana aksharam, no? Mahodaya. Yeah. Oh. Avasane vihaya, every place else you have to end with the swara. Swara. So No, but yeah. एकः क्षणं किं करोमि तत्र प्रायः ड्राप् प्रायः तद् अस्तु कुर्मः अधुना प्रयत्नं कुर्मः Mahodaya, even the third line, even if you split it the other way, it comes as 12. It will come as 12, but in some instances it won't. In many instances, actually, it will. So if you look at Bhargo Devasya Dhimahi also, earlier it came, we were able to calculate up to 12. But from what I understand, it may not happen always. But I have not tried experimenting it that way. So let us try doing it this way. So let us say cha, lach, cha, ru, shundam. Okay? Ja, gat, tra, na, shaun, dam. So 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12. So in this case it comes. So in both ways it comes. But specifically Saumya Mahodaya insists on counting it this way. Maybe it will have an implication elsewhere. I don't know. We'll fall into a trap elsewhere. We will accept it for now. Prayaha. Anantaram punaha kenapi अन्येन क्रियते वा कनद्दन्तकाण्डम् इति अहं प्रयत्नं करोमि महोदय कृपया क्रियताम् क न कृपया इक् प्लस् आ इन प्लस आ इद् प्लस इद् प्लस इन प्लस इत् प्लस आ न इद् प्लस इद् प्लस आ इद् प्लस इत् प्लस आ इन प्लस इत् प्लस आ क प्लस आ प्लस क प्लस आ इक् प्लस् आ इक् प्लस आ इन प्लस इड् प्लस या प्लस इव प्लस ई इप प्लस आ इत् प्लस इब प्लस आ इड प्लस इग प्लस आ न इंग is ing plus ig plus a that's what I said. Okay. Ich plus a in plus id plus am
So मिलित्वा तावत् प्रायः 12 किल 6, 7, 8, 9, 10, 11, 12. Correct. Yes. So द्वादशेव. ओके तादृशं तत्रापि केनापि अन्यः क्रियते वा नो चेत् अग्रे सरामः अस्तु चिन्ता मास्तु वयम् अग्रे सरामः शिवप्रेमपिण्डं भजे वक्रतुण्डं शिव प्रेम पि इण्डं भजे वक्रतु इण्डं 1 2 1 2 3 4 5 6 7 8 9 क्षम्यताम् 1 2 3 4 5 6 7 8 9 10 11 12 अत्रापि द्वादशाक्षराणि वर्तन्ते एव अनन्तरं अत्र वयं पुनः एकवारं वयं तत्र प्रयत्नं कुर्मः अविनमपमनय विष्णोः दमय मनः शमय विषय मृगतृष्णां भूतदयां विस्तारय तारय संसारसागरतः इति विष्णुषट्पदेः प्रथमः श्लोकः एतस्मिन् श्लोके वयं यथा पश्यामश्चेदेव वयम् अवगन्तुं शक्नुमः प्रतिपादे अक्षराणां गणना तत्र समानं नास्ति अतः वयं प्रयत्नं कुर्मः केनापि क्रियते वा तत्र भवानेव आह्वयतु महोदय रोहिणी महोदय अनन्तरं राजश्री महोदय अनन्तरं अहं कर्तुं शक्नोमि अस्तु महोदय कृपया क्रियताम् what the counting counting या अविनमपमनाय विष्णोः तत्रैव okay. So 1 2 3 4 5 6 7 8 9 so dasa तत्र एकक्षणम् अविनमाय किञ्चित् दोषाय भासते महोदय कोऽपि जानन्ति वा एतत् श्लोकम् अविनमपमनय विष्णोः श्रुतम् एकः क्षणं पश्यन् अस्मि अविनयम् अपनय अस्तु अविनयमपनय विष्णोः कृपया प्रयत्नः क्रियताम् तादृशमेव given here no na ya ma pa na ya vishnoho. So this fully is one akshara. Ish, in, o, visarga. Militva ekameva akshara. So that's a action. सत्यम् अनन्तरम् अत्रापि दा मा या मा न शा मा या विषय मृग तृष्णाम् तत्र नकारात्
अनन्तरम् अकारः विसर्गः अस्ति तत् सर्वम् एकमेव स्वीकर्तव्यं वा? सत्यम्। इष् इण् ओ विसर्गः सर्वं क्षम्यतां, द्वितीये पादे। ओ एवं द्वितीयपादे तत्रापि इष्णाम् इति एकमेव मिलित्वा एकमेव अक्षरम्। गमय मनः तत्र। So I just talking about this. Tatra, it does not end in a swara, right? So a, but it is at the end of the pada. So we will count this vyanjanam into this aksharam only. So one thing we can take for a rule is we cannot count an aksharam without a swara. So for example, so let me repeat this: we cannot count an aksharam without a swara inbuilt into it. So if we take Trishnam. So if we take, sorry, it is very difficult for me to write like this, but I am prayatanam karomi kinchit. Trishnam iti asti kila. Tatra asmagam niyamam anusritya swarakshara paryantam ganana bhavatu iti niyamaha yata vayam anusaramaschet Trishna iti ekam aksharam bhavati. Anantram im iti pruthak tishtati kila. Tad एकम अक्षरम इति न वक्तुं शक्नुमः किमर्थम् इत्युक्ते तत्र स्वरः एव नास्ति. It is not even an aksharam, so it has to be counted with this only. Trishnam अवगम्यते वा? पुनः वदामि वा? अवगम्यते। पुनः वदामि वा? आम् अस्तु, पुनः वदामि एकवारं. So अत्र पश्यन्तु. So according to the rule, you have to start with a swara, you have to end with a swaraksharam, but you have to drop the first swara. You have to count until the end of the next swaraksharam, right? So if in all these cases, id plus a, im plus a, I plus a, im plus a, in plus aha, ish plus a, im plus a. So it goes on. But if you come to Ishnam, so if you come to Trishnam, let us take Trishnam. So if you say, I will count from here. So, sorry. So let us say you, so let me try here. So if you say, if you do this, it plus ish plus in plus a, right? So you're counting all of this as one aksharam. This is correct. Then what will you do to this im, Trishnam? It will sit separately. It will be left out, right? Mahodaya, Kshamita. T plus r, rikaraha is a swara. Sorry. Yes. Tatra rikaraha asti. It tr. Yeah. So sorry. Let me do this again. There's good catch. 1 second, Mahadev. Yes. So that is why I actually put it separately. When I actually split it, I actually put it separately for that reason. Okay, 1 second. Where is the eraser now? 1 second. Eraser. Eraser. I think this is the eraser. Okay. So as Rukmini Mahodaya pointed out, punaha ekavaram pradarshayami. So here it plus r. This will be one akshara because it is ending with a swaraksharam. Okay, now if you take Ishnam, ish plus
in plus a, right? So let us say you only count up to this and you count im, so you count all of this as one aksharam and then you count at the end, you count im, right? But then the problem will be, this is not even an aksharam then. You cannot count this as an quote unquote aksharam because this is not an aksharam. It is not makara, it is only im. It is only a vyanjana varna. So, atra ganana yataha padante asti tasya gananam atra eva bhavati. Ishnam iti ekameva aksharam bhavati. भवतु नाम तत्र मिलित्वा 15 अक्षराणि इति भासते किल। पंचदश। अत्र पश्यन्तु भूतदयां विस्तारय तत्र 12 अक्षराणि तत्र तारय संसार सागरतः तत्र 10 महोदय third pada, I don't know how you got 12. Okay, sorry, I'm counted wrongly. Dashas. 4, 5, 6. No, 1, Ashta, 2, 3, ashta. 4, 5, 6, 7, 8, 8. Ashta. So clearly each pada has different number of letters. So 10 in 1, 15 in 1, 8 in 1, 10 in 1. So almost we are seeing 3 different numbers in 4 padas. Vishama padaha iti vayam vadamah tadrishanam. Punaha यतत् अहं गृहकार्यरूपेण अहं प्रेषयामि। न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न वृत्तिर्ममैव गतिस्त्वं त्वमेका भवानी। एतस्मिन् श्लोके वृत्तिः इति पदं दृष्ट्वा तत् स्वीकृतवान्। वृत्तिम् इति तत्रापि अस्ति, परन्तु तद् गृहकार्यरूपेण प्रेषयामि। तद् केवलं तद् समपादाः एव तद्। सो एकः प्रश्नः अस्ति महोदय। अस्तु महोदय। पूर्वस्मिन् स्लैड् मध्ये न पूर्वतन स्लैड् मध्ये अत्र द्वितीयपादे दमयमनः अस्ति किल, अत्र नः अस्ति, नकारः अकारः विसर्गः तत्सर्वम् एकम् अक्षरमेव एकाक्षररूपेण एव स्वीकर्तव्यं वा? सत्यम्। इन् प्लस् अह इति वयं तत्र स्वराक्षराणां यथा वयं तद् प्रायः स्वराक्षरं नास्ति एव, विसर्गः इति पृथक् एव, परन्तु अपि अम् अह इति वयं वदामः किल स्वराक्षराणाम् अन्ते। अतः इन् प्लस् अह एकमेव भवति। अम् अस्ति चेदपि तावदेव करणीयम्। धन्यवादः। पुनः तत्र पश्यन्तु पादः इति एतस्मिन् विषये वयं पठामः। किञ्चित् निमिषद्वयं वा निमिषत्रयं वा तत्र दद्मः। संस्कृते यथा वयं जानीमः काव्ये पद्यं गद्यम् इति द्विविधः भेदः भवति किल। Try to do the full screen again. So
पादः इत्युक्ते 1/4 of a श्लोक एक तत्र पदे एव अस्ति पादः इत्यस्य पदे एव पादः इत्युक्ते एकस्य श्लोकस्य अर्धस्य अर्धभागमेव पादः इति उच्यते अतः at the end of 2 padas वयं अर्धव्याम इति वयं स्थापयामः एकदण्डं स्थापयामः अनन्तरं सम्पूर्ण पादस्य अन्ते वयं दण्डद्वयं स्थापयामः पूर्णव्यामः इति वयं वदामः अर्धव्यामः is that 1 mark instead of a comma. So technically comma is not used in Sanskritam as far as I know. Bhanu Mahodaya कृपया परिष्क्रियतां यतः मम दोषः वर्तते चेत् अर्धविरामः पूर्णविरामः अस्ति सत्यं परन्तु तत्र कमा इति वयं न स्थापयामः तदर्थम् एकदण्डं दण्डद्वयम् इति वयं स्थापयामः अनन्तरम् एषः वयं तद्विद्धि प्रणिपातेन इति प्रथमः पादः परिप्रश्नेन सेवया इति द्वितीयपादः उपदेक्ष्यन्ति ते ज्ञानम् इति तृतीयपादः ज्ञानिनस्तत्त्वदर्शिनः इति चतुर्थपादः तद् एकस्मिन् छन्दसि अस्ति भवन्तः सर्वे अपि जानन्ति एव एतत् श्लोकम् अनन्तरम् अधर्श्चोर्ध्वं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्माणुबन्धीनि मनुष्यलोके तत्रापि चत्वारि पादाः वर्तन्ते परन्तु प्रतिपादे अक्षराणां गणना भिन्नः अस्ति इति कारणात् छन्दः अपि भिन्नः भवति परन्तु तत् केवलं मया तत्र स्थापितं किमर्थम् इत्युक्ते पादः इति विषय कान्सेप्ट् कथं भवति इत्यस्मिन् विषये एव ज्ञातुम् अत्र महोदय उच्यताम् पादः अर्धव्यामः is it like ending of one concept? It is the ending of 2 padas. So in a padyam, in a given padyam, so this is one padyam, right? Tadvidhi pranipadena pariprashnena sevaya upadekshanti te jnanam jnaninas tattvadarshina. In this padyam, 1/4 is called 1 pada. Just like we say this, right? Sapada ekavadanam, sapada dvadashavadanam iti. So 1/4 is called 1 padaha. So prathamaha padaha, dvitiya padaha, tritiyaha padaha, chaturthaha padaha. Tadrisham vayam vadamah. No. My question was like the prathama and the dvitiya pada together constitute one concept, one idea, and then the third and fourth have another idea. Not it's always, like, right? It may not be the case always. Okay. So, उदाहरणार्थम् अहं तद् दर्शितवान् परन्तु तादृशम् एव भवेत् इति नियमः न तद् परन्तु after 2 padas we use a purna vyamaha at the end of all the 4 padas, meaning at the end of the padyam we use 2 purna vyamaha. So that is dandatvaya. Again, just to differentiate between a samapada shloka, we just counted the number of aksharas, right, previously. So this is a samapada shloka. So galadana gantam bilat prangashantam iti shlokam shiva bhujangat maya svikritam tad samapadaha. प्रत्यस्मिन् पादे द्वादशाक्षराणि एव भवन्ति परन्तु विष्णु षट्पदी स्तोत्रे
अविनमपमनय विष्णोः इत्यस्मिन् स्तोत्रे तत्र असम अथवा विषमपादः इति वयं वदामः। विषमपादः इत्युक्ते प्रत्यस्मिन् पादे अपि अक्षरगणना भिन्ना भवति। अतः in one pada there are 10 aksharas, in the other pada there are probably 15, 12, etc. So those are usually rare. Tadrisha vishamapada padyaha viralaha eva. Anantaram अद्य प्रायः वयं स्थगयामः इति मन्ये। किमर्थम् इत्युक्ते लघुः गुरुः इति विषयः किञ्चित् अवधानं दत्वा पठनीयं। परीक्षायामपि निश्चयेन ते पृच्छन्ति। अतः अग्रिमवर्गे वयं कुर्मः इति अहं चिन्तयामि। भवन्तः किं वदन्ति? आं सत्यं। मम समयः अस्ति एव, परन्तु बहु मुख्यः विषयः तद्। एवमेव कुर्मः महोदय। धन्योऽस्मि भानुमहोदय, धन्योऽस्मि। प्रश्नः अस्ति महोदय। Mahodaya, whenever we are counting, we count with E, like the different, like whenever there is a counting, like can we go in the big? Yes, because you are always mentioning E. This first one, this is then it would be year, or like how would be the counting? Could you repeat that again, part, please? Yes, Mahodaya, but for which pada you are asking? Abhinayamapanaya Vishnu you are asking, or maybe the last one in the beginning you were saying like you were counting always the E first for the counting purpose. That part could you repeat again? What? Is the question clear? Sorry, Mahodaya, I don't think I got it. Could we go to the last slide on this? The second slide of your presentation. Yeah, no, the next one. This one. This one? Not this one. I the think next the previous one. This one. No. I think this one. E, you were counting in the beginning whenever like we were saying. No, not this one. Maybe the next one. Oh, the next. Sorry. Here, like some. Okay. You were counting like that. No, it is not. I think I'm sorry. I didn't mean to say E. I said ig. Ig. So ig is a vyanjana varnaha, right? गकारः अपि वक्तुं शक्नुमः वा? गकारः प्रायः गकारः इति वयं वक्तुं शक्नुमः। गकारः अकारः, लकारः अकारः। Okay. सत्यं। So when we have the ga akshara with the halanta, we can call it gakara, or some people call it as ig, because it is not ga, it is because ga needs akara. So ga with a halanta, some people call it ig, some people call it as gakara. Gakara. Okay. So, Mahodaya, here, so some people say ig, right? One of my adhyapikas used to say, you cannot even say ig, because there itself there is a swarakshara. E is there. So even without that, you cannot even say a vyanjana without swarakshara. So if you have to say, you can only say g, something like that. So it won't even be heard well. अतः एव केचन जनाः गकारः इति उच्यन्ते। परन्तु गकारः तत्रापि अकारः अस्ति। महोदय, एकक्षणं महोदय, अग्रे एकवारं गच्छतु कृपया। अन्तिम स्लैड् यदा अत्र चत्वारि पादाः सन्ति, परन्तु साधारणतया वयं अत्र
चत्वारि आवल्याः सन्ति। सत्यं। परन्तु साधारणतया वयं पादद्वयम् एकाम् आवल्यां लेखिष्यामः, अनन्तरं द्वितीयाम् आवल्यां तृतीय-चतुर्थपादां लेखिष्यामः। मिलित्वा लिखामः। सत्यं, मिलित्वा लिखामः। सत्यं लिखामः। सर्वं भूत्वा केवलं द्वि आवल्याम् एव भवन्ति। नियमः अस्ति वा कति आवल्याः भवेत् इति? तद् मम अपि प्रश्नः वर्तते महोदय। मया दृष्टं तादृशः न। वयं तादृशमपि लिखितुं शक्नुमः। चत्वार्यः आवलीः अपि स्वीकृत्य लेखितुं शक्नुमः। नो चेत् द्वे आवल्ये अपि लेखितुं शक्नुमः। अस्तु, धन्यवादः। उभयोरपि समीचीनम् इति एव वदन्ति। So I think if others did not get Mahoday's Prashna, which I also had earlier, so this is the question. So normally, if you look at most books, it will be like this. It will be like this, and then this will be like this. But it appears as if there are only 2 padas, but actually there are 4 padas. So by definition, like this, or so by definition, all the shlokas or all padyas should be made of 4 padas. I won't use the word shlokas. Atra chandas loke chando loke tasya artah binnah. Shlokaha iti vayam yatha vayam उपयोगं कुर्मः तद् छन्दो लोके भिन्नः अर्थः भिन्नः तस्य। अतः अहं पद्यम् इति स्वीकरोमि। पद्यम् in a given padyam, by definition you should have 4 padas. So even if you write it in 2 lines, it may have to be split up as 4, because pada itself means 4. It means 1/4, right? Pada means 1/4. Correct. So you have to have 4. Is this a feature of Anushtup Chandas? Correct. Because so I have, that is why I put Anushtup and Trishtup next to each other. So the first one is Anushtup. Adhaschor Dhvam Prasadastasya Shakha is Trishtup. So if you look at Trishtup and Anushtup, in both there are 4 padas, but it will appear when you are looking at Bhagavad Gita, it will appear like what Bhanu Mahadaya pointed out. It will appear like this, as if this has 2 and that has 4. This is how it will be written in most textbooks. This is how it will appear, right? यथा तादृशमेव भासते किल साधारणतया यथा वयं पुस्तकं पश्यामः तादृशमेव तत्र प्रायः भवेत्। परन्तु यथा वयं क्रमशः वयं पठामः तद् वयम् अवगच्छामः तादृशं न इति। Even though Trishtup is written in 4 lines and Anushtup is written in 2 lines, तादृशं न एतदेव समीचीनम् एतदेव स्पष्टम् इति वयम् अवगच्छामः। विष्णु सहस्रनामम् अपि अनुष्टुप् छन्दः वा? सत्यम्। अनुष्टुप् छन्दसः विषये वयम् अन्तिमे वयं पश्यामः। साधारणतया ते वदन्ति अनुष्टुप् इति एकमेव छन्दसः नाम न, तद् अनेकेषां छन्दसाम् अनेकासां छन्दसां मेलनम् एव. It is a group of many chandas. That was my question, because Vishnu Sahasranamam does not have this kind of a breakup, like Correct. 1/4
and then, 2 lines make one padyam. It's not like that. These are single lines. So that was my question. So why is this Anushtup Chandas? And that is also Anushtup Chandas. That was my question. So that is why this is why we say, so Chandas is used loosely to loosely as meter, but it's actually Vrittam, which is meter, and Chandas is an umbrella term for many Vrittas. So under Trishtup Chandas you can have 2 or 3 different. So under Trishtup you can have Vasanta Tilaka, and you can have what is the other one? So Vasanta Tilakam and Indra Vajra. So sorry. So let me put it this way. So Indra Vajra and Upendra Vajra both can fall under Trishtup Chandas. So Trishtup is the name of the Chandas, but Indra Vajra and Upendra Vajra are Vrittis, right? So but Trishtup is the Chandas. Similarly, Anushtup is Chandas, and there are so many Vrittams under Anushtup. Okay. So technically, we should only say Indra Vajra Vrittam, Upendra Vajra Vrittam, but we loosely call it Chandas. Indra Vajra Chandas, Upendra Vajra. So we loosely say that is the name of the Chandas, but that actually name of the Vrittam. महोदय, एकः प्रश्नः. Shamyata Mahodaya, time is up. Let us do the Mangala Shlokam and continue the conversation, if you don't mind. Agrima Guruvasare Kaksha Asti Va Mahodaya? Astu Mahodaya. Astu. Shanivasare Parashvahe Kaksha na Bhavishyati. Tadanantara Shanivasare Raghuvamshasya Anvayarachanam Antima Shlokadvayam Pathamah. धन्यवादः महोदय. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. सर्वेषामपि दीपावली शुभाशयाः. धन्यवादः. भवन्तमपि. धन्यवादः महोदय. रिकार्डिंग स्थगयामि वा? अस्तु महोदय. रुक्मिणी